Namaste, dear friends and readers. Today we will be chanting the Prakriti Purushakrita Ganesha Stotra from Mudgala Purana. Prakriti Purushavuchatuhu Namaste Gananathaya Swasamvedyamayayate Nirakara Swarupa Vai Shundayasya Virajate Yasya Dehascha Sakaraha कंठादः परिकथ्यते अभेदयेतयोर्जातस्तेन त्वं वै गजाननः चतुर्विधं निजानं दाद्वेदेषु कथितं भवेत् एकम् अव्यक्तरूपं च द्वितीयं समरूपकम् तृतीयं सत्स्वरूपं च चतुर्थं यत् सदा ह्यसत् चतुर्हस्तस्वरूपं ते तेन त्वं वै चतुर्भुजः तवोदरे स्थितं सर्वं तेन लम्बोदरस्मृतः मायामायिकरूपं च द्वौ पादौ द्विविधं च ते एते सर्वे गणाडुण्ढे त्वदीया नात्र संशयः गणनाथोऽसि तेन त्वं नाम्नाख्यातश्च सर्वदा एतादृशो निजात्मा सा वावयोर्ध्यान आबभौ स्वसंवेद्यतया ध्यातो भक्तानुग्रहकारकः भक्ताभिमानभावेन देहधारी स्वयं ह्यभूत् एतैश्च लक्षणैर्युक्तो गणेशो नामधारकः धन्यं सर्वं कृतं स्वामिन् येन त्वं देहवान् अभूः स्वानन्दवासभृत्साक्षात् हृदि नित्यं स्थिरो भव नमस्ते विघ्नराजाय नमस्ते विघ्नहारिणे भक्तानां वैह्यभक्तानां विघ्नकर्त्रे नमोऽस्तु ते कर्मणां फलदात्रे च ज्ञानानां सिद्धिदायिने अमेयभक्तये तुभ्यं सर्वाधाराय ते नमः किं कर्तव्यं दयासिन्धो तदेवाज्ञापय प्रभो तव भक्तिं महातीव्रां देहिनौ गणनायक एवं स्तुतिं समाकर्ण्य परितुष्टो गणाधिपः मेघगम्भीरया वाचा हर्षयन्नब्रवीत्तदा श्रीगणेश उवाच साधु साधु महाबाघौ यदुक्तं स्तोत्रमुत्तमं मम प्रीतिकरं सर्वकामदं प्रभविष्यति धर्मार्थकाममोक्षाणां दायकं पुष्टिवर्धनं कारागृहस्थितानां च मोचकं लक्षपाटतः मारणोच्चाटनादीनां नाशकं तत्तथैव च एकविंशतिवारं य एकविंशद्दिनावधि पठेत्तु यदि वै भक्त्या स ईप्सितफलं लभेत् ब्रह्मभूयकरं चैतन्निष्कामपठनाद् भवेत् भवतोस्तपसा तुष्टः स्तोत्रेणानेन भावतः प्रीतो दास्यामि सम्पूर्णं भवद्भ्यामीप्सितं च यत् बिन्दुमात्रस्वरूपेण यस्थितं ब्रह्म शाश्वतम् तस्मात् चतुर्विधं विश्वं प्रकटं संभविष्यति प्रकर्षेण च सर्वेषां कृतिस्तस्माद् विनिसृता प्रकृतिस्तेन ते नाम भविष्यति जनेष्विदम् सृष्ट्वा चतुर्विधं विश्वं बन्धहीना भविष्यसि मदीयां भक्तिमचलां प्रकृते प्राप्स्यसि ध्रुवम् जनास्त्वदीय भक्तिं ये करिष्यन्ति सकामतः निष्कामतश्च तेभ्यस्त्वं सर्वं दास्यति शोभने
चतुर्विधेऽप्ययं शेते पुरेते नैव पूरुषः सोऽहं मात्रात्मको भावी नाना सर्वत्र तिष्ठतु सर्वाकारविहीनोऽयं तत्र भ्रान्तो भविष्यति बिम्बबिम्बितभावेन प्रकृतौ मोहितः सदा स्वयं मोहविहीनः सः सोऽहं मात्रात्मकः सदा मत्प्रसादात् भवेन्नित्यं ब्रह्म सोऽहं सुखात्मकः मदीया भक्तिरचला भविष्यति तवापि च तया बन्धविहीनस्त्वं तथा मान्यो भविष्यसि तव भक्तिं करिष्यन्ति जना भावेन संयुताः तेभ्यस्तदीप्सितं सर्वं दास्यसि त्वं न संशयः ब्रह्मभूयपदं चैव दास्यसे योगसेवया साक्षात् पुरुषरूपस्त्वं सर्वसत्तात्मको भव प्रकृतौ वीर्यमाधत्स्व सर्वसत्तात्मकं विभो तेनेयं सर्वसु विश्वे सृजिष्यति न संशयः सृष्ट्वा चतुर्विधं सर्वं पालनं हरणं तथा कर्तव्यं कालयोगेन करणीयमिदं स्मृतम् सर्वेषां प्रकृतिर्माता पिता पुरुष उच्यते नानारूपाणि नामानि कल्पयिष्यन्ति वै जनाः इत्युक्त्वा गणराजस्तु तत्रैवान्तरधीयत प्रकृतिः पुरुषश्चैव यथा ज्ञप्तौ प्रचक्रतुः इति प्रकृतिपुरुषयोः गणेशस्तुतिः।